श्रीविघ्नेश्वरज्ञानं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं जाये सर्वविघ्नोपशान्तये सुमुखश्चैकदन्तश्च कपिलो गजः कन्निका लम्बोदरश्च विकटो विघ्नराजो गणाधिपधूमकेतुर्गणाध्यक्ष फालचन्द्रो गजानन वक्रतुण्डसूर्पकन्नो हेरम्ब स्कन्दपूर्वज षोडशतानि नामानि य पटे श्रृनुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तदा सद्ग्रामेण सर्वकार्येषु विघ्नस्तस्य न जायते ॐ नमः ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ फालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ सूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ गणाधिपतये नमः सर्वकार्यविजयमुलकु सर्वमङ्गलमुलकु नमः ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं जयेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं पूर्वभक्तानां एकदं